श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 76। गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनात् आहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम्। स्मृत्वा स्मृत्वा पशुपशुदृशः प्रेमभारः प्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन्। माहात्म्य प्रतिमपि शृणं गोकुलं प्राप्य सायं त्वद्वार्ताभिः बहुसरमयामास नन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः। दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितानि उच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनः गद्गदां वाचमूचुः सौजन्यादीनि च परबिदाम् अप्यलं विस्मरन्त्यः। श्रीमन् किं त्वं पितृजनकृते प्रेक्षितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा। रासक्रीडालुलितललितं विश्लतत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपुः। एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयन् सोऽथ विज्ञानगर्भैः भूयस्ताभिः मुदितमधिभिः त्वत्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वातैव प्रसरति मिथः सैव चोत्स्वापलापाः चेष्टाः प्रायः त्वदनुकृतयस्त्वन्मयं सर्वमेयं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयं। राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैः अरमयदयं त्वत्प्रियामुत्पलाक्षी येष्यामिद्राग् अनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यातिति तव गिरा सोकरो निर्व्यथास्ताः
एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु। नित्यानन्द आकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयौघात्। श्रीकृष्णाय परब्रह्मणे नमः।